भाग्यदा हस्तेभ्यो महादय पदा मम गुणो नानाविद्ये भूषिता भक्तारिष्टो फलपत्र हरिहर ब्रह्मादित्यं संविता पद्मावस्वापङ्गदौ शङ्खचक्रनिधितौ जगदौ सदागरजक्तं श्री शुक्रत्वरा भुवनी च लक्ष्मी पापात्वराभ्यां सुजनेव लक्ष्मी सन्त्वाधिवद्रदं तौ जस्यास्यतं च लक्ष्मी परमा हृदयदस्तौ शरणादं विन्दस्तौ लक्ष्मी महालगिरिविदल्लारविन्दतौ स्वतन्त्रदाय स्वरूप्याय तस्मै भुजङ्गदोराख्याय पुष्पाणि गोसके। ॐ भूर्भुवस्सुतसवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। गाय शरीधारं शरीधारं शरीरोदरं शरीरोदरं स्वाहा स्वाहा जगन्नो गायत्री पुष्पाणि गोस्वामी गायत्री भगवती पुष्पं स्वाहा संस्कार वीक्षणं तक्षणं चैवोत्तारणं चावबन्धनं देवत्राणं अमर्तिगणभावत्राणं नर्मदानि धर्माय ज्ञानाय नमः वैराग्याय नमः शिष्याय नमः ब्रह्मणे नमः महालक्ष्म्यै नमः हस्ते भुजं गायत्री स्वाहा कविदन्ते विधानवसि स्वाहा प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा गुणाते आचमन्यं स्वधा हस्ते पुष्पन्दोराध्याय गृहीत्वा भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ गायत्री जपे तव चरणारविन्द युगले पुष्पाणि पूजते। ॐ ध्याये नित्यं महेशं रजतौ गिरिवं चारुचन्द्रा रत्नाकल्पे ज्वलङ्गपरशु मृगवरा पीतिहस्तं प्रसन्नं पद्मासीनं सन्तप्ता च्युतममर्गणं व्याघ्रपुटे वधानं विस्ताद्यं विश्ववन्द्यं निखिलभयहरं पञ्चरत्नं त्रिनेत्रं त्र्यम्बकं ଶିବଙ୍କୁ ଦେଇଦେବ ମନ୍ଦିରକୁ ନେଇଯିବ। नमः शिवाय काशी विश्वनाथेश्वराय महादेवाय शिवाय काशी विश्वनाथेश्वराय महादेवाय अर्घ्यं स्वागतं नमः पुष्पाणि गोस्वामी नमः शिवाय काशी विश्वनाथेश्वराय पुष्पं स्वाहा नैवेद्य संस्कार भीषणं रक्षणं चैव तारणं चावबन्धनं देवत्राणं अमर्त्य भावत्राणं भगवतानि नमः शिवाय काशी विश्वनाथेश्वराय महादेवाय स्वाहा विजन्ति यावसी स्वाहा प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा गुणाते आतमन्यं सदा हस्ते पुष्पं हस्ते नागेन्द्रं कृतशेखरं जपवटी शूलं कपालं करै खड्गं दन्तदत्रिनेत्रपीडसद् पञ्चाननं सुन्दरं व्याघ्रत्वकपरिधानमदनिलयं श्रीनीलकण्ठं हरे ॐ त्र्यम्बकं यजामहे शिवं। ॐ वन्दे देवो उमापतीश्वरं वन्दे जगत्कारणो वन्दे परमभूषणं मृगधरा वन्दे पशुरापति वन्दे शुच्यं सदान्वहिरण्यं वन्दे मुकुन्दप्रिये वन्दे वन्दनाशयनं वन्दे शिवकल्पतरं। ॐ त्र्यम्बकयामहे पुष्पार्गरामतुभ्यं शिवाय काशी विश्वनाथेश्वराय महादेवाय करुणारविन्दतौ प्रियमधुराख्याय पुष्पाणि पार्वतीदेव्यामि पार्वतीदेव्यामि पार्वतीदेव्यत्रागच्छ यागच्छ यदिष्ट अत्राधिष्ठानं गुरु आवाहन संस्थापनं श्रीरामं श्रीयोदरं सर्वगुणमण्डलं देवतारं अमृतगुणमहावतारं ब्रह्मभजामि। पार्वतीदेव्य। यजन्ते विधानमस्ति स्वाहा प्राणाय स्वाहा अपानाय स्वाहा ध्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा गौराते आतमन्यं स्वधा हस्ते बिलपत्रौ गृहीत्वा सर्वलक्षण संपन्ना मोर्तेन्दो चतुर्भुजं शङ्खचक्रं धरं उद्यद्दिशूलनिर्भिन्नमयिषा सिंहवाहिनी मुक्ता कामवत्सकण्ठमुनिभिस्तुतिपाठकै सिद्धदेवगणाधीशा कुमारी विश्वसेविता सर्वकाम प्रदं दुर्गा वरदां गौतमचला ॐ उदिष्ट पुरुषे हिंसते भयं संकष्टं ॐ पार्वती डाबा डाबा। ओम शं देवदेवाय सर्वं दैवदेवाय संसर्पाय नमः सर्पाय नमः।